विद्विषावहै। ओम शांति शांति शांतिः। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्। सर्वेभ्यः नमो नमः। अद्य सम्भाषणवर्गस्य अन्तिमं दिनम् अस्ति। अन्तिमे दिने केचन बिन्दवः तान् बिन्दून् पश्यामः, वाक्यानि वदिष्यामः। अद्य आरभ्य आजपासून, अद्य आरभ्य आजपासून। पश्यतु, ध्यानेन शृण्वन्तु। अद्य आरभ्य प्रातः 6 वादने उत्तिष्ठामि। अद्य आरभ्य प्रातः 6 वादने उत्तिष्ठामि। अद्य आरभ्य, अद्य आरभ्य। अद्य आरभ्य प्रातः भ्रमणार्थं गमिष्यामि। अद्य आरभ्य, अद्यारभ्य, अद्य आरभ्य, अद्यारभ्य। अन्यथा अद्य आरभ्यः अपि सम्यक् नास्ति दोषः। अद्यारभ्य प्रातः भ्रमणार्थं गमिष्यामि। अद्य आरभ्य। अद्य आरभ्य सा योगाभ्यासं करिष्यति। अद्य आरभ्य सा योगाभ्यासं करिष्यति। अद्यारभ्य सा अभ्यासं करिष्यति। अद्यारभ्य सा अभ्यासं करिष्यति। हाँ, अद्य आरभ्य गणेश पूजां करोमि। एकमेकं वाक्यं वदन्तु। अद्य आरभ्य भवान्, भवती किं किं करिष्यति, किं किं करोति, वदन्तु। क्रमं वयं सर्वे जानीमः। अंजलि, धनश्री, बीना, किरण, संतोषः। अद्य आरभ्य वयं संस्कृतभाषां प्रतिदिनं पठिष्यामः। अद्य आरभ्य वयं संस्कृतभाषां प्रतिदिनं पठिष्यामः, वदिष्यामः च। अग्रे। अद्य आरभ्य नामस्मरणं करोमि। अद्य आरभ्य नामस्मरणं करोमि। नाम जपामि। उत्तमम्। एकः एव आधारः, नाम, ईश्वरस्य नाम। तेन नाम्ना जीवनं सफलं भविष्यति। अस्तु, अद्य आरभ्य बीना अद्य आरभ्य अहं नियमित पठामि। अद्य आरभ्य अहं प्रतिदिनं पठामि। ओके सर। प्रतिदिनं पठामि। अद्य आरभ्य। अग्रे किरण भगिनी। अद्य आरभ्य अहं चायं न पिबामि। चायं न पिबामि। मा पिबतु, स्वास्थ्याय सम्यक् नास्ति। अस्तु, अग्रे। अद्य आरभ्य प्रतिदिनं अहं व्यायामं करोमि। उत्तमम्। अद्य आरभ्य नवनीतं न चोरयतु। एतत् वाक्यं
यशोधायाः एव भविष्यति अस्ति आसीत् अद्यारभ्य नवनीतं न चोरयतु भो कृष्ण अन्यथा दण्डयामि हस्तेन ताडयामि। उत्तमम्। अद्य आरभ्य नवनीतं न चोरयतु। अद्य आरभ्य केवलं संस्कृतं संस्कृतगृहस्य निर्माणं करिष्यामि। यत्र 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 तत्र नामानि लिखामि। द्वारं, वातायनं, व्यजनं, दण्डदीपः, गोलदीपः, उत्पीठिका, कपाटिका, सर्वत्र संस्कृतं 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 केवलं संस्कृतम्। अद्यारभ्य असत्यं न वदामि। अद्यारभ्य असत्यं न वदामि। अद्यारभ्य असत्यं न। अद्य आरभ्य समयं वृथा न यापयतु। अद्य आरभ्य समयं वृथा न यापयतु। 5 निमेषाः सन्ति तर्हि एकं वाक्यम् एकं बिन्दुं स्मरतु। 5 वाक्यानि लिखतु। चित्राणि पश्यन्तु। अद्य अहं प्रेषयिष्यामि। चित्राणि पश्यन्तु। चित्रं दृष्ट्वा स्मरन्तु। अद्यारभ्य समयं वृथा न यापयतु। अद्य आरभ्य उत्तमम्। अद्य आरभ्य मौनम् आचरामि। सप्ताहेषु 7 दिनानि सन्ति। तेषु एकस्मिन् दिने मौनम् आचरामि। किमपि न वदामि। किमपि टङ्कनमपि न करोमि। किमपि लिखामि न लिखामि अपि। मौनम् आचरामि। मौनं सर्वार्थ साधनम्। अस्माकं संस्कृतविश्वे एका पंक्तिः अस्ति। मौनं सर्वार्थ साधनम्। यदि सर्व अर्थं साधयितुम् इच्छति, अर्थ इत्युक्ते धर्म अर्थ काम मोक्ष, यदि धर्म अर्थ काम मोक्षः, यदि 4 पुरुषार्थाः प्राप्तुम् इच्छति तर्हि मौनम् आचरतु। अतः अद्य आरभ्य मौनम् आचरामि। अद्य आरभ्य युक्ताहारं कुर्वन्तु। अद्य आरभ्य युक्ताहारं कुर्वन्तु। रात्रिसमये अतीव भोजनं मा कुर्वन्तु। रात्रिसमये ओदनं मा खादन्तु। रात्रौ अस्माकम् उदरं मन्दं भवति। पचनक्रिया मन्दं भवति। अतः अधिकं मा खादन्तु। युक्ताहारं कुर्वन्तु। एकमेकं वाक्यम् अनन्तरम् अग्रे गच्छामः। अद्य आरभ्य शीघ्रं शीघ्रम् अंजलि भगिनी। अद्य आरभ्य मधुरं न खादामि। उत्तमम्। यदि मधुरं न खादति तर्हि सर्वे अवयवाः उत्तमाः भविष्यन्ति। उत्तमम्। अग्रे। अद्य आरभ्य अहं समयं भोजनं करोमि। समयेन भोजनं करोमि। वेळाने किंवा समये भोजनं करोमि। वेळेवर। अद्य आरभ्य यथा समयं भोजनं करोमि। समये भोजनं करोमि। वेळेवर। उत्तमम्। अग्रे अग्रे शीघ्रं शीघ्रम्। अद्य आरभ्य अहम् अत्यल्प आहार खादामि। युक्ताहारं कुर्वन्तु। अत्यल्प अपि न। नात्यश्नतस्तु योगोऽस्ति न चैकान्तमनश्नतः न चाति स्वप्नशीलस्य योगो भवति दुःखः। नात्यश्नतस्तु योगोऽस्ति। अति अश्नः यः
अत्यल्पं खादति तस्यापि किमपि सफलं न भविष्यति। अतः भगवान् उक्तवान् युक्ताहार विहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य समथिंग योगो भवति दुःखः। युक्ताहार विहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः। आदौ नात्यश्नतस्तु योगोऽस्ति न चैकान्तं मनश्नतः न चाति स्वप्नशीलस्य जाग्रतो नैव चार्जुन। आम् अग्रे तुलनार्थे कोऽपि वक्तुम् इच्छति? अस्तु। तुलनार्थे इव वत् तुलनार्थे पश्यन्तु वाक्यानि सरलम् उपयोगं प्रयोगः भवति सम्यक् एव। पुत्री जननी इव आचरति। पुत्री जननी इव आचरति। इव पुत्री जननी इव खादति। पुत्री पिता इव चलति। तूष्णीं भवतु, म्यूट। यदा अहं वदामि तूष्णीं भवन्तु। पुत्रः जनकः इव आचरति। विसर्गलोप अभवत्। पुत्रः जनक इव आचरति। यथा जनकः करोति तथा बालकः अपि करोति। एतत् वाक्यं पुत्रः जनकः इव आचरति। इव पुत्री जननीवत् आचरति। इव वत् समानम् एव। पुत्री जननीवत् आचरति। पुत्रः जनकवत् आचरति। पुत्रः जनकवत् आचरति। वदन्तु वाक्य एकमेकं वाक्यं। शिष्यः गुरु इव गुरुः इव शिक्षा आचरति। ओके। शिष्यः गुरुः इव पाठयति। वत् अपि एकं वाक्यं। शिष्यः गुरुवत् पाठम् आचरति। आचरति म्हणजे करणे। गुरुवत् पाठं पाठयति। अग्रे अग्रे। युवकः कुम्भकर्णः इव निद्रां करोति। युवकः कुम्भकर्णः इव निद्राति। निद्रां करोति निद्राति एकमेव। वत् योजयित्वा वदतु एकं वाक्यं। युवकः कुम्भकर्णवत् शयनं करोति निद्राति। अस्तु अग्रे अग्रे अग्रे। अर्जुनः कृष्णवत् कृष्ण उपदेशवत् आचरति। कृष्ण उपदेशवत् आचरति। ओके। कृष्ण उपदेशवत् आचरति। सरलम्। अहं मातृवत् दृश्यामि। अहं मातृवत् पश्यामि। म्हणजे मी आईसारखे दिसते। न दिसते। अहं मातृवत् अस्मि। आहे मी आहे। दिसते आहे एकमेव। मी आईसारखी आहे आणि मी आईसारखी दिसते। मम रूपः मातृवत् अस्ति। मम रूपं मातृवत् अस्ति। आम् सरलम्। अग्रे।
वदन्तु एतदेव अस्तु विभक्तिविशेषः अग्रे द्वितीये सत्रे पश्यामः उत्तम अतिशय अतीव महत्वपूर्णं विशेषणं रामः पश्यतु विशेषणं रामः ताटकां मारयति रामः ताटकां मारयति अत्र कोऽपि विशेषणः नास्ति रामस्य कृते ताटकायाः कृते कोऽपि विशेषणं किमपि विशेषणं नास्ति वीरः रामः दुष्टां ताटकां मारयति अत्र पश्यतु वीरः दुष्टां एते विशेषणे स्तः सरलम् पश्यतु वीरः रामस्य विशेषणं दुष्टां ताटकायाः विशेषणं सरलं विशेषणं कः नियमः सरलं नियमं कः नियमः यल्लिङ्गं यद्वचनं या च विभक्ति विशेषस्य तल्लिङ्गं तद्वचनं सा च विभक्ति विशेषणस्य सरलमस्ति यत् विभक्ति यत् लिङ्गं यत् वचनं विशेषणस्य अस्ति तदेव विभक्ति वचनं लिङ्गं यद् विभक्ति वचनलिङ्गं विशेषस्य अस्ति तदेव विभक्ति वचनलिङ्ग विशेषणस्यापि पश्यतु कीदृशः बालः कथं प्रश्नः प्रष्टव्यः ध्यानेन शृण्वन्तु बालः कीदृशः बालः उन्नतः बालः उन्नतः बालः कीदृशः बालः उन्नतः बालः वीरः बालः कीदृशः बालः वीरः सज्जनः बालः कीदृशः बालः सज्जनः बालः धीरः बालः कीदृशः बालः धीरः स्थूलः बालः कीदृशः बालः स्थूलः एतानि विशेषणानि वामनः बालः उन्नतः वामनः उंच लहान ठेंगणा वामनः बालः अग्रे श्रेष्ठः बालः श्रेष्ठः बालः अग्रे सुन्दरः बालः चतुरः बालः कीदृशः बालः चतुरः बालः दुष्टः बालः दुष्टः बालः एतानि कानि विशेषणानि विशेषणानि सुन्दरः रामः श्रेष्ठः कृष्णः वामनः अर्जुनः स्थूलः भीमः धीरः नकुलः सज्जनः सुग्रीवः वीरः आञ्जनेयः उन्नतः अंगदः दुष्टः रावणः चतुरः विभीषणः एतावत् विशेषणानि भवन्ति सरलं वाक्यनिर्माणार्थं नास्ति समयः अतः सर्वं आदौ वयं
दृष्ट वयं द्रक्ष्यामः अनन्तरं समयः अस्ति चेत् वाक्यानि वदामः। पश्यतु, बाला, कीदृशी बाला, कीदृशः पुल्लिङ्ग, कीदृशी स्त्रीलिंग स्त्रीलिङ्ग। अस्तु, बाला। हम्म, हम्म, हम्म। बाला, उन्नता बाला, उन्नता किरण, अयो न, उन्नता, वीरा, वीरा बाला, सज्जना बाला, धीरा बाला, स्थूला बाला, वामना बाला, श्रेष्ठा बाला, सुंदरी बाला। कुत्र कुत्र आ भवति, स्त्रीलिंगे कुत्र कुत्र ई भवति। चतुरा बाला, चतुरा बाला, दुष्टा बाला। अवगतम्? अवगतम्। मराठी मध्ये अपि समानमेव। कीदृशं, कीदृशं नपुंसकलिङ्गे। पश्यन्तु, मित्रं, मित्रं शब्दः नपुंसकलिङ्गः अस्ति। आम्, मित्रम्, उन्नतं मित्रम्, उञ्च, उन्नतं मित्रं, वीरं मित्रं, सज्जनं मित्रं, धीरं मित्रं, स्थूलं मित्रं, वामनं मित्रं, श्रेष्ठं मित्रं, सुन्दरं मित्रं, चतुरं मित्रं, अन्तिमं विशेषणं किमस्ति? दृष्टम दुष्टम दुरुस्त म्हणताय तुम्ही, दुष्टं, दुष्टं अरे. मित्रं, रे रे दुष्टं. दुष्ट। पश्यतु, पश्यतु, पुरातनगृहं, पुरातनगृहं, नूतनगृहं, पुरातनवस्त्रं, नूतनवस्त्रं, पुरातनग्रामः, नूतनग्रामः, पुरातन नूतन, पुरातनगृहं, नूतनगृहं। वदन्तु, पुरातन नूतनम् एकमेकं वाक्यम्। पुरातनं वाहनं पुरातनं न, नूतन पुरातनं न, न- पुरातनं न, पुरातनं न, पुरातन, पुरातन पुरातन वाहनं नूतन वाहनं नूतन यानं, पुरातन यानम्। अग्रे शीघ्रं शीघ्रम्, अंजलि क्रमेण वदन्तु। पुरातन अंकनी, नूतन अंकनी। पुरातन अंकनी, नूतन अंकनी। अंकनी इत्युक्ते पेन्सिल्। अग्रे पुरातन शाटिका नूतन शाटिका। नूतन शाटिका, उत्तमम्। पुरातन आसन आसन आसन्दः, आसन्दः नूतन आसन्दः नूतनासन्दः, पुरातनासन्दः, सन्धि। पश्यतु, बहुजलं पिबामि, बहुजलं, किञ्चित् जलं पिबामि, बहुजलं, किञ्चित् जलं, बहुजलं। गजः बहु अन्नं खादति, गजः बहु अन्नं खादति, पिपीलिका, पिपीलिका किंचित अन्नं खादति, पिपीलिका किंचित अन्नं खादति। हाँ, वदन्तु, बहु किंचित। अंजलि बहु संस्कृतं पठति, सामवेदः किंचित संस्कृतं पठति।
वदन्तु बहु किञ्चित् अहं बहु चायं पिबामि आम् कः किञ्चित् पिबति बहु किञ्चित् शब्दद्वयं तत्र आगच्छति पुत्रः किञ्चित् चायं पिबति अग्रे शीघ्रं शीघ्रम् अहं बहु कार्यं करोमि वेदां किञ्चितं कार्य करोति किञ्चितं न किञ्चित् कार्यं करोति करोति अहं बहु कार्यं करोमि वेदा किञ्चित् कार्यं करोति हा वदन्तु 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 अस्तु पश्यन्तु उन्नतः बालकः वामनः बालकः उन्नतः वृक्षः वामनः वृक्षः उन्नतः पुत्रः वामनः पुत्रः उन्नतः वामनः परन्तु उन्नतः पुल्लिङ्गः एव विसर्गः अस्ति उन्नतः अमिताभः उन्नतः अमिताभः वामनः वामनः सुरेशः सुरेश अग्रे हाँ उन्नतः वामनः पश्यतु वामनः हरिणः वामनः हरिणः उन्नतः चित्रोष्ट्रः उन्नतः चित्रोष्ट्रः वामनः उन्नतः उन्नतः कुंभकर्णः उन्नतः कुंभकर्णः वामनः वामनः उन्नत वामनः एव अग्रे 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 वदन्तु वदन्तु एकमेकं वाक्यम् उन्नतः उन्नतं भवनं वामनं भवनं किन्तु अद्य पुल्लिङ्गः एव अस्ति अतः पुल्लिङ्गम् एव स्वीकरोमि उन्नतः वामनः तर इमारतला इमारतच ना भवनं भवनम उन्नतः भवनम वामनः गृहम म्हणून काय म्हटलं तुम्हाला उन्नतं गृहं वामनं गृहं विशेषण उक्तवान् नियमम् उक्तवान् यद्लिङ्गं यद्वचनं या विभक्ति कुंभकर्णः उन्नतः शूर्पणखा उन्नता मित्रम् उन्नतं लिङ्गभेदेन विशेषणभेदः अपि भविष्यति अस्तु किं किं पठामः हा स्थूलः युवकः स्थूला तरुणी स्थूलः युवकः स्थूला तरुणी कृशः युवकः कृशा तरुणी स्थूलः युवकः स्थूला तरुणी कृशः युवकः कृशा तरुणी वदन्तु वदामि कृशः बालिका बालकः कृशा कृशः बालिका हाँ कृशः बालकः बालकः कृशा बालिका बालिका स्थूलः स्थूलः आचार्यः कृशः आचार्यः अस्तु नो बॉडी शेमिंग दीर्घः मार्गः ह्रस्वः मार्गः लघु ह्रस्व दीर्घः मार्गः ह्रस्वः मार्गः चञ्चलः इदानीं पठामि एव द्वितीये सत्रे पठिष्यामः
चञ्चलः वानरः, चञ्चलः बालकः, चञ्चलः पुत्रः, चञ्चलः पतिः, चञ्चलः गुरुः, चञ्चलः शुनकः, चञ्चलः शिक्षकः, चञ्चलः वानरः। शान्तः, चञ्चलः शान्तः, शान्तः युवकः, चञ्चलः शान्तः। विशालमीनः, एकनिमिषम्। पश्यन्तु पश्यन्तु। अरे बापरे, हा. सर इथे आपण आता ते दीर्घ मार्ग म्हटलंय, तर शॉर्टकटला ह्रस्व मार्ग असं म्हणू शकतो का? शॉर्टकट शॉर्टकटला मार्ग नाही. दीर्घः ह्रस्वः, शॉर्टकट ना. वळणावळणाचा रस्त्याला रस्व म्हणू. वळणावळणाचा छोटा मोठा. रुंद रुंद आणि अरुंद असं का मग? येस येस येस. लास्ट काही पॉइंट्स. अन्तिमः बिन्दवः। विशालमीनः विशालमत्सः, लघुमीनः लघुमत्सः मत्स्यः, विशालमीनः विशालमत्स्यः, लघुमत्स्यः विशाल लघु. पूर्णता वाची अस्तु. अलम, जेव्हा आपल्याला एक गोष्ट पुरे पुरे म्हणायचं असतं तेव्हा अलम भोजनेन, अलम हसनेन, अलम अलम संस्कृतेन. इदानीम् अलम संस्कृतेन अनन्तरम् इतोपि संस्कृतं पठामः. सर्वेषाम् अभिनन्दनानि, भवन्तः भवत्यः सर्वे संस्कृतं सम्यक् पठितवन्तः. इदानीम् इतोपि अभ्यासः आवश्यकः. संस्कृतं पठतु, संस्कृतं शृण्वन्तु, संस्कृतं लिखतु, मां प्रश्नान् पृच्छन्तु, गणे किमपि वार्तालापं कुर्वन्तु. यदि कोऽपि
शङ्का अस्ति चेत् पृच्छन्तु। यत्र कुत्र संस्कृतसम्भाषणं भवति तत्र सहयोगं ददातु, सहभागी भवतु, सहभागिनः भवन्तु। इतोपि संस्कृतविषये ज्ञातुं जिज्ञासा भवेयुः। अस्माकं हृदयेषु संस्कृतस्य ज्ञानं वर्धितुं, संस्कृत ज्ञातुम् इतोपि जिज्ञासा भवेत् इति मम आकांक्षा, इति मम प्रार्थना। इदानीं वयं विरमामः। सेप्टेम्बर् मासे वा अक्टोबर् मासे पुनः एकवारं एतावत् एव इत्थं संस्कृतं वर्गं पुनः स्वीकरिष्यामः। किञ्चित् नूतनान् बिन्दून् पठामः, इतोपि कथां शृण्मः, इतोपि संस्कृतं पठामः, संस्कृतं वदामः। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। हरिः ओम श्री गुरुभ्यो नमः। हरिः ओम। सर्वेभ्यः नमो नमः। सर्वेभ्यः नमो नमः। नमो नमः, धन्यवादः।